नमस्ते वार्ता संस्कृतं प्रति स्वागतम् अयमत्र डॉक्टर प्रशांतः अयमत्र डॉक्टर हरिकृष्णः आदौ प्रमुखाः वार्ताः अद्य वार्ता संस्कृतस्य नवमं जन्मदिनं नववर्षेभ्यः प्राक् जनमाध्यमेन प्रारब्धा इयं वार्तावली संस्कृत वार्ता प्रसारणं विश्वप्रथमं वैयक्तिक माध्यमं प्रति भवति जनम टीवी इतर भाषासु यथा ट्रोल इत्ययं तत्त्वं जनेषु मनोरंजनं जनयति तथैव करोति संस्कृत भाषायामपि ट्रोल संस्कृत इत्ययं जालपुटः एवं च प्रतिदिनं अयं जालपुटः प्रसिद्धः जायमानश्च वर्तते वयं मलयाल प्रभृतिषु भाषासु ट्रोल चित्राणि पश्यामः प्रायः हास्यात्मकानि भवन्ति इमानि चित्राणि एषा शैली इदानीं संस्कृतभाषायामपि प्रचुरप्रचारम् आप्नोति पीएम श्री आकुलम केन्द्रीयविद्यालयस्य संस्कृताध्यापकेन तथा लाइव संस्कृत संघस्य सदस्येन श्री शिवकुमार वर्येण आरब्धा इयं प्रणाली आनुकालिक प्रसक्तानां विषयाणां हास्यात्मकतया चित्रीकरणमेव ड्रोल संस्कृत पद्धत्याः मुख्यम् उद्देश्यम् समाजे चर्च्यमानान् प्रासंगिक विषयान् स्वीकृत्यैव श्री शिवकुमार वर्येण ड्रोल संस्कृत चित्राणि निर्मीयन्ते एवं च अनेन शिवु संस्कृत इति यूट्यूब सरणी अपि सञ्चाल्यते अत्र अनेकाः संस्कृतकथाः एवं संस्कृतबालकविताः च तेन प्रकाश्यन्ते अस्याः सरण्याः मुख्यम् आकर्षणं भवति इतरभाषासु विख्यातानां गीतानां संस्कृतभाषायाम् अनुवादः मलयाल चलचित्रस्य मुख्यधारा नायिका मंजू वारियर निदेशकः श्री मेजर रविः संगीत निदेशकः श्री बिजिबाल चलचित्र नटः श्री बालाजी नियमसभा सामाजिकः श्री वी के प्रशांत प्रभृतयः अनेके महान्तः जनाः एतादृशानां गीतानां प्रकाशनं स्वकीय फेसबुक पुटद्वारा विहितवन्तः इति अस्याः प्राधान्यं प्रचारं च दर्शयति संस्कृतमार्गे ट्रोल संस्कृत तथा शिबु संस्कृत च इतोपि बहुदूरं अग्रे गच्छेदिति सर्वेषां संस्कृतप्रेमिणां प्रार्थना वर्तते वार्तादलं जनम्